इदाभ्यकल्पयन् मुखं किमशोको बाहुक उरुपादा उच्यते स्वाहा। ओं ब्राह्मणो अस्य मुखम् आसीद बाहुरयन्यघृताः उरु तदसजद वैश्व पदभ्यां शूद्रो अजायत स्वाहा। ओं चंद्रमा मनसो जातस्यो श्रियो अजायत श्रुतद्वैश्य प्राणस्य मुखादग्निरजायत स्वाहा। ओं नाभ्या आसीदन्तरिक्षं शिषणो द्यौ संवर्धतः पदभ्यां भूमिर्दिशः श्रुतास्तथा लोका अकल्पयन् स्वाहा। ओं सप्तस्याशन परिधयस्त्री सप्तशमिदः कृताः देवाय दग्ध्यं तमना अब्धनन् पुरुषं वसुं स्वाहा। ओं यज्ञेन यगमयजान्ददेवा अस्तानि धर्माणि प्रथमानि आसन् तेहनाकं महिमानः सचन्दजत पूर्वे साध्या